जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत्समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 42 श्लोका नंबर 1। अथ 42 सर्गः। ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवुस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः। विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसाञ्च निमित्तानि क्रूराणि प्रतिपेदिरे। ततो गतायां निद्रायां राक्षस्यो विकृताननाः तद्वनं ददृशुर्भग्नं तञ्च वीरं महाकपिम्। सता दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकार सुमहद्रूपं राक्षसीनां भयावहम्। ततस्तु गिरिसङ्काशमतिकायं महाबलम् राक्षस्यो वानरं दृष्ट्वा पप्रच्छुर्जनकात्मजाम्। कोऽयं कस्य कुतो वायं किन्निमित्तमिहागतः कथं त्वया सहानेन संवादः कृत इत्युत। आचक्ष्मनो विशालाक्षी मा भूत्ते सुभगे भयं संवादमसि तापाङ्गी त्वया किं कृतवानयम्। अथाब्रवीत्तदा साध्वी सीता सर्वाङ्गशोभना रक्षसां कामरूपाणां विज्ञाने का गतिर्मम। यूयमेवास्य जानीत योऽयं यद्वा करिष्यति अहिरेव ह्यहिः पादान् विजानाति न संशयः। अहमप्यतिभीतास्मि नैव जानामि को ह्यहम् वेद्मि राक्षसमेवैनं कामरूपिणमागतम्। वैदेह्या वचनं श्रुत्वा राक्षस्यो विद्रुता द्रुतं स्थिताः काश्चिद् गताः काश्चिद् रावणाय निवेदितुम्। रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीमं रावणाय न्यवेदिषुः। अशोकवनिका मध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादस्तिष्ठत्यमितविक्रमः। न च तं जानकी सीता हरिं हरिणलोचना अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति। वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया। तेनैवाद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं प्रमृष्टं प्रमदावनम्। न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी देवी स तेन न विनाशितः। जानकी रक्षणार्थं वा श्रमात् वा नोपलक्ष्यते अथवा कश्रमस्तस्य सैव तेनाभिरक्षिता। चारुपल्लवपत्राढ्यं यं सीता स्वयमास्थिता प्रवृद्धः शिंशपावृक्षस् स च तेनाभिरक्षितः। तस्योग्ररूपस्योग्रं त्वं दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन वनं तेन विनाशितम्। मनः परिगृहीतं तां तव रक्षो गणेश्वर कस्सीतामभिभाषेत यो न स्यात् त्यक्तजीवितः। राक्षसीनां वच श्रुत्वा
रावणो राक्षसेश्वरः चिताग्निरिव जज्वाल कोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नश्रुबिन्दवः दीप्ताभ्यामिव दीपाभ्यां सार्चिषः स्नेहबिन्दवः आत्मनः सदृशान् वीरान् किङ्करान्नाम राक्षसान् व्याधिदेशमहातेजा निग्रहार्थं हनूमतः तेषामशीतिसाहस्रं किङ्कराणां तरस्विनां निर्ययुर्भवनात् तस्मात् कूटमुद्गरपाणयः महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनूमद्ग्रहणोन्मुखाः ते कपिं तं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकम् ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः आजग्मुर्वाणरश्रेष्ठं शरैरादित्यसन्निभैः मुद्गरैः पट्टिशैः शूलैः प्रासतोमरपाणयः परिवार्य हनूमन्तं सहसा तस्थुरग्रतः हनूमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षितावाविध्यलाङ्गूलं ननाद च महाध्वनिम् स भूत्वा तु महाकायो हनूमान् मारुतात्मजः पुच्छमास्फोटयामास लङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महता चानुनादिना पेतुर्विहङ्गा गगनादुच्चैश्चेदमघोषयत् जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिश्च प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां तस्य सन्नादशब्देन ते भवन् भयशङ्किताः ददृशुश्च हनूमन्तं सन्ध्यामेघमिवोन्नतम् स्वामि सन्देशिनः शङ्कास्ततस्ते राक्षसाः कपिं चित्रैः प्रहरणैर्भीमैरभिपेतुस्ततस्ततः स तैः परिवृतः शूरैः सर्वतः स महाबलः आससादाय संभीमं परिघं तोरणाश्रुतम् स तं परिघमादाय जघानरजनीचरान् सपन्नगमिवादाय स्फुरन्तं विनतासुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः सूदयामास वज्रेण दैत्यानिव सहस्रदृक् सहत्वा राक्षसान् वीरः किङ्करान् मारुतात्मजः युद्धाकाङ्क्षी महावीरस्तोरणं समवस्थितः ततस्तस्माद्भयान्मुक्ताः कतिचित्तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् स राक्षसानां निहतं महाबलं निशम्य राजा परिवृत्तलोचनः समाधिदेशाप्रतिमं पराक्रमे प्रहस्तपुत्रं समरे सुदुर्जयम् इत्यार्षे श्रीमद् रामायणे
वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे द्विचत्वारिंशः सर्गः। जानकीकान्तस्मरणम्। जय जय राम राम।